क्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवम् देवो न खलु कुशलस्पन्दितुमपि अत हरिहर प्रणन्तुम् स्तोतुम् वा कथमकृतपुण्यः प्रभवति तनीयासम् पांसुन् तव चरणपङ्केरुहभवम् विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम् वहत्येनम् सौरिः कथमपि सहस्रेण शिरसाम् हरिः सञ्चुत्यैनम् भजति वसिधोधूलन धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरे जडानाम् चैतन्यस्तबकमकरन्दस्रुतिजरे दरिद्राणाम् चिन्तामणिगुणनिका जन्म जलधोः निमग्नानाम् दंष्ट्रामुररिपुवराहस्य त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासी प्रकटितवरा भीत्यभिनय भयात्रातुम् दातुम् फलमपि च वाञ्चासमधिकम् चरण्ये लोकानाम् तव हि चरणामेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि शोभमनयेत् स्मरोऽपि त्वाम् त्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हिमोहाय महता दनु पौष्पाम् मधुकरमयी पञ्चभिसिकाः वसन्तः सामन्तो मलयमरुदायोधनरदः तदाप्यैकः सर्वम् कामपि कृपाम् अपाङ्गा ते लब्ध्वा जगदिदघमनङ्गो विजयते क्वणः करिकलभ कुम्भस्तनता परीक्षीणा मध्ये परिणत सरश्चन्द्र वदना पासम् स्मृणिमपि दधाना करतलै पुरस्तादास्ताम् नः पुरमतिथुराहो पुरुषिक सुदा सुरविटपि वाटी परिवृते मणिद्वीपे दीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वाम् धन्या कतिचन महे महेमूलाधारे कमपि मणिपूरे हुतवहम् ितम् स्वादिष्टाने हृदि मरुतमाकाशमुपरि मनोऽपि ब्रूमध्ये सकलमपि बित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसे पत्या विहरसे सुधाधारास्तारैश्चरणुगलान्तर्विगलितैः प्रपञ्चम् सिञ्चन्ति पुनरपि रसाम्नायमः सः अवाप्य स्वाम् भूमिम् भुजगनिभमत्युष्टबलयम् कृत्वा स्वपशि कुलकुण्डे कुहरिणे